अथ श्रीहनुमत्पञ्चरत्नं स्तोत्रं वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गम् सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं
चिरमिः निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग्भवति विताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिः निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग्भवति विताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिः निखिलान् भोगान् भुक्त्वा श्रीरामभक्तिभाग्भवति विताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम्
एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग् भवति। वीताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदूताढ्यं वातात्मजमध्यभावये हृदम् तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं
दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग्भवति विताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग्भवति विताखिलविषेच्छं जातानन्दाश्रपुलकमत्यच्छं सीतापतिदुताढ्यं वातात्मजमध्यभावये हृदं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यं सम्बरवैरीशरातिगम्बूजदलविपुललोचनोदारं कम्बुगलमनीलदिष्टं बिम्बज्वलितोष्टमेकं वलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत् पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिहिनिखिलान् भोगान् भोक्त्वा श्रीरामभक्तिभाग्भवति इति श्री हनुमत् पंचरत्नम स्तोत्रं सम्पूर्णम्।